अस्तु मन्यः मङ्गलाचरणं कुर्मः। ॐ विश्वानिदेव सवितर्तुरितानि परासुराय भद्रं तन्न आसुव वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्त कौमुदीयं विरच्यते श्रौत्रार्हन्ति च नैवं नैर्महर्षिभिरहृदिगुन्तोष्टुयमानोऽप्यगुणो विभुर्विजयते तराम् पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः पाणिनिकात्यायन पतञ्जलिभ्यः शब्दविद्यासम्प्रदायकर्तृभ्यो नमः ऋषिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः नमः। अस्माभिः गते पाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र पूर्वकृदन्तप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य षष्टितमः पाठः अस्माकं क्रमे प्रवृत्तः अभूत्। तत्र आदौ अस्माभिः सूत्रं पठितं क्रव्ये च इति। क्रव्ये उपपदे अदधातोः विट् इति प्रत्ययः भवति इति अस्य सूत्रस्य अर्थं वयं दृष्टवन्तः। तत्र क्रव्यात् इति उदाहरणं साधितवन्तः। तत्रोक्तं पूर्वेण सिद्धे वचनं नाम अदोनन्ने इत्यनेनैव प्रकृते विट् प्रत्ययः सिद्ध्यति। अतः पुनरपि इदं वचनं यदुक्तं तत् अणबाधनार्थम् अस्ति, अणप्रत्ययस्य बाधनाय अस्ति इति। अणि तु सति अन्यथा क्रव्याद इति रूपम् अकारान्तम्। क्रव्याद इति अकारान्तः शब्दः सिद्धः भवेत्, क्रव्यादः इति च अनिष्टं स्यात्। अतः अणः बाधनाय इदं सूत्रमत्र कृतम्। आममांसभक्षकः इत्यपि तत्र उक्तम्। अपक्वमांसभक्षकः यः सः क्रव्यात् भवति इति। तर्हि तत्र क्रव्यादोस्रप आशरः इत्यत्र क्रव्याद इति अकारान्तः शब्दः कथं सिद्धः भवति इति अ, तत्र उक्तं। विशेषः पूर्वपक्षः उपस्थापितः, ततः समाधानमुक्तं। पक्वमांसशब्दे उपपदे अण्, पक्वमांसम् अत्ति यः सः क्रव्यादः भवति। अत्र उपपदं यद्भवति पक्वमांसम् इति, तस्य स्थाने क्रव्यादेशः पृषोदरादीनि यथोपदिष्टम् इति सूत्रेण भवति इत्यत्र विस्तरेण अस्माभिः चर्चा गते पाठे कृता। एतावान् विषयः गते पाठे पठितः मान्यः। एषः आम् षष्टितमः पाठः अस्माकं क्रमे आसीत्। अधुना तावत् अस्माकं क्रमे एकषष्टितमः पाठः आरब्धः भवति। तत्र गतपाठमादाय भवतां कश्चन प्रश्नः यदि तर्हि भवन्तः प्रष्टुम् अर्हन्ति। अस्तु, इदानीम् एकषष्टितमस्य पाठस्य आरम्भे वयम् अग्रिमं सूत्रं पठामः। अग्रिमं सूत्रं भवति
दुहः कब्घश्च इति। अस्य सूत्रस्य पदच्छेदं पदपरिचयम् आदौ प्राप्नुमः। दुहः पञ्चमी विभक्तेः एकवचनान्तम् अस्ति। कपु इति प्रथमाविभक्तेः एकवचनान्तम् अस्ति। घः इत्यपि प्रथमाविभक्तेः एकवचनान्तम् अस्ति। च इति तु अव्ययपदम् अस्ति। तत्र दुहः नाम दुह प्रपूरणे इति अत्र धातुः भवति दोहनार्थे। अत्र सूत्रार्थः न कृतः, साक्षात् उदाहरणं दत्तं वर्तते। सूत्रार्थं भवन्तः अत्र एकक्षणं व्याख्यायां द्रष्टुं प्रभवन्ति। सुपि उपपदे, सुपिस्थ इत्यतः सुपि इत्यस्य अनुवृत्त्या एवं लभ्यते। तत्र उपपदं सप्तमी स्थम् इत्यनेन उपपदे इति अर्थः लभ्यते। नाम कस्मिंश्चिदपि सुबन्ते उपपदे सति दुह् इति धातोः कप् स्यात्। कप् इति प्रत्ययः भवति। प्रकृतेः प्रकृतिः का अस्ति अत्र? दुह् इति अस्ति। घश्चान्तादेशः दुह् इत्यत्र यः हकारः अस्ति तस्य हकारस्य स्थाने घ इति आदेशः अपि भवति इति सूत्रस्य उदाहरणं भवति। तत्र उदाहरणं मूले दत्तं कामदुघा इति। काचित् धेनुः कामधेनुः इति नाम्नापि प्रसिद्धा वर्तते। देवधेनुः वस्तुतः तु सर्वापि गौः अस्मिन् जगति या अस्ति, देवलोकस्य कल्पना यदि अस्ति तर्हि देवलोके विद्यमाना वा भवतु, अस्मिन् भूलोके वा विद्यमाना भवतु, सर्वापि गौः कामधेनुः एव भवति। दुग्धं ददाति अथवा न ददाति, उभयथापि सा कामधेनुरेव भवति। तस्याः महत्त्वं तावत् सङ्कीर्त्यते वैदिकवाङ्मये। अस्तु, अतएव धेनुः इत्युक्तं। तावत् गौः तस्य विग्रहं करोति। कामम् अर्थात् अपेक्षितं दुग्धे। हम्म, हाँ, यद् अपेक्षितमस्ति, इष्टम् अस्ति, अभीप्सितम् अस्ति, तत् दुग्धे आत्मनेपदपक्षे रूपम् अस्ति। परस्मैपदपक्षे तु दोग्धी इति अस्ति। उभयपदी एषः धातुः भवति, परस्मैपदी अपि आत्मनेपदी अपि। परन्तु या सा धेनुः अस्ति सा तु नाम प्रपूरयति, दुह प्रपूरणे इति। यद्यद् अपेक्षितं वर्तते तत् तस्य तस्य सर्वस्यापि प्रपूरणं करोति, पूरयति इति। अतः कामम् इति उपपदे दुह धातोः कार्यद्वयं जातं। कप् प्रत्यय, कपः पकारस्य इतसंज्ञा भवति, ककारः यः सः उच्चारणार्थः भवति, अ इति अवशिष्यते। काम अम् दुह आ। ततः तत्र अनेनैव सूत्रेण हकारस्य घकारादेशः। काम अम् दुघ अ, सुपोधातु प्रातिपदिकयोः इत्यनेन अम् इत्यस्य लुक्, काम दुघ अ, काम दुघ। अजाद्यतष्टाप् इत्यनेन टाप् इति प्रत्ययः भवति। कामदुघा लता शब्दवत् रमा शब्दवत् वा रूपाणि भवन्ति इति। इति अस्य सूत्रस्य विशेषः। प्रत्ययः तु सूत्रेण एकः एव क्रियते, कप्।
परन्तु घकारान्तादेशः धातोः क्रियते हकारस्य घकारः इति इति अत्र विशेषः। अत्र महोदय कीदृशसमासः अस्ति? कामम् अपेक्षितं दुग्धे सर्वत्र इत्युक्ते सर्वत्र उपपदसमासः एव अस्ति। कामं उपपदम्। कामम् अर्थात् अपेक्षितम्। अपेक्षितं तु कामम् इत्यस्य दुग्धं, पर्यायपदम्। परन्तु दुग्धम् अपेक्षितं किल, कामम् अपेक्षितं दुग्धे इत्युक्ते हा, तत्र अर्थः बोध्यते वा? हा, नाम आम्, वस्तुतः दोग्धी एतस्य केवलः दोहनं करोति दुग्धस्य इत्येव अर्थः न। दुह प्रपूरणे न प्रपूरयति, सर्वम् अस्माकं कृते अपेक्षितं यद्यत् अस्ति तत् ददाति। सर्वम् अस्माकं गृहे सर्वविधम् अपि धनधान्यम् ऐश्वर्यम् आरोग्यं कुशलं क्षेमम् इत्यादिकं पूरयति। गृहे सर्वविधं कुशलं यद्भवति, कुशलस्य अभीप्सा या भवति, इच्छा या भवति, सः कामः भवति। कामः नाम इच्छा। मम गृहे क्लेशः न भवतु, आरोग्यं भवतु, सन्ततयः भवन्तु, सर्वे सुखिनः भवन्तु, आनन्दे भवन्तु, एतादृशं कामं दुग्धे अर्थात् प्रपूरयति या सा कामदुःखा भवति। अतः ओ, दुग्धे इत्युक्ते इच्छापूर्ति करोति इति एव अर्थे अस्ति वा? आमां अस्तु। तत् ओ प्रपूरयति, अस्तु, अतएव पूरयति, अस्तु तस्य अस्तु। मूलार्थं वयं पश्यामः यदि दुः प्रपूरणे इति अस्ति। प्रपूरणं करोति नाम प्रकृष्टरीत्या पूरणं नाम सर्वविधमपि अस्माकं जीवने यदस्ति तत् पूर्णतां नयति। या यदि सा अस्ति गृहे, तर्हि कः यः कोऽपि अभावः अस्माकं गृहे न भवति इति अतः तत्र उच्यते। अतः एव यदा वस्तुतः गोदोहनं यत्र गृहे जायमानम् अस्ति तत्र सर्वेपि पदार्थाः सन्ति इति मन्यते। नाम दोहनं तु एकः विषयः, नाम दुग्धं ददाति इति तदर्थे तु अस्ति एव धातुः, परन्तु साक्षात् सः अर्थः नास्ति। साक्षात् अर्थः अस्ति नाम यत्र गौः अस्ति तत्र सर्वविधमपि जायमानम् अस्ति, सर्वविधः अपि तत्र अ, अपेक्षितः सर्वविधोऽपि पदार्थः अस्ति इति तत्र समन्वयनं करणीयं भवति। स्पष्टं वा महोदय? आम् आम् महोदय, आम्। अग्रिमं सूत्रं पश्यामः। तत्र आम्, सप्ततितमम् एतत् सूत्रं, पञ्चसप्ततितमम् अग्रिमं सूत्रम् अस्ति। एकवारम् अष्टाध्याय्यामपि यदि दृष्टिपातः भवति तर्हि एका स्पष्टकल्पना भवति। दुःखः कब्खश्च तत्र पश्यतु। मन्त्रे श्वेतबहोक्थशः स्फुरोडाशोणिन् अवेयजः विजुपे छन्दसि आतो मनिन् क्वनिब्वनि पश्च अन्येभ्योऽपि दृश्यन्ते इति। दुः कब्घश्च अन्येभ्योऽपि दृश्यन्ते। अधुना यत् सूत्रम् अस्माभिः पठनीयं वर्तते कौमुद्यां तदस्ति अन्येभ्योऽपि दृश्यन्ते इति। मध्ये कानिचन सूत्राणि सन्ति, तानि विशेषेण वेद सम्बद्धानि सन्ति। मन्त्रे, मन्त्रः नाम वेदः। छन्दसि, छन्दः नाम वेदः। अतः वेदे एव एतैः कार्यं क्रियते। परन्तु एतैः यत् कार्यं क्रियते, यतः किं क्रियते, मन्त्रेषु णिन् प्रत्ययः क्रियते, पुनश्च अग्रे प्रत्ययः अस्ति अत्र मनिन् क्वनिप् वनिप्, एते प्रत्ययाः सन्ति। एते प्रत्ययाः क्वचित् अन्यत्र अन्यत्रापि दृश्यन्ते। तत् अस्माभिः इदानीं पठनीयं वर्तते। अष्टाध्याय्यम् ईषदृष्टिपातः यदि जातः तर्हि अत्र विषयस्य अवगमनाय सरलता भविष्यति।
अन्येभ्यो विदृश्यन्ते इति अस्ति। आम्, तर्हि अन्येभ्यः इति पञ्चम्यन्तं भवति, अपि इति अव्ययपदं भवति। दृश्यन्ते इति दृशिरप्रेक्षणे इति धातोः कर्मणि लट्लकारस्य बहुवचनम् अस्ति। दृश्यते, दृश्येते, दृश्यन्ते क्रियापदं तिङन्तं पदम् अस्ति। तत्र कथयति छन्दसि इति निवृत्तम्। विजुपे छन्दसि इति अस्ति खलु सूत्रम्, अधुनैव अष्टाध्याय्यां दर्शितं। तदेव अत्र पश्यन्तु, व्याख्याता अपि स्मारयति। विजुपे छन्दसि आतो मनिन् क्वनि बनि पश्च इत्यधिकारे इदं सूत्रं, नाम अस्मिन् अधिकारे एतत् सूत्रं वर्तते। हम्म, ततः हा, निवृत्तं छन्दसि इति निवृत्तं, तदेव कथयति व्याख्यानादिति भावः। हा, व्याख्यानं क्रियते, व्याख्यानं च लक्ष्यानुसारी भवति। कानिचन लक्ष्याणि सन्ति, अर्थात् उदाहरणानि सन्ति, येषु उदाहरणेषु एतैः नाम इतः पूर्वं विद्यमानैः सूत्रैः ये प्रत्ययाः क्रियन्ते, यथा मनिन् क्वनिन् बनिन् विच् इत्यादयः, अ, एते लोके अपि क्वचित् अपेक्षिताः। अतः तत्र लौकिकान् प्रयोगान् अथवा लक्ष्याणि दृष्ट्वा व्याख्यानं क्रियते। व्याख्यानेन च एषः निश्चयः क्रियते यत् तत्र अ, एते मनिन् इत्यादयः प्रत्ययाः अन्येभ्यः अपि धातुभ्यः दृश्यन्ते इति। हम्म। तर्हि मनिनि अन्यो नकारः इति इकारः उच्चारणार्थः, क्वनिपि वनिपि च पकारः इति इकारः उच्चारणार्थः। नाम वदामि, पश्यन्तु। नाम गतसूत्रेभ्यः प्रत्ययाः सङ्कलिताः खलु, तर्हि मनिन् इत्यत्र यः नकारः तस्य इति संज्ञा भवति। नकारोत्तरवर्ती यः इकारः नाम प्रथमः यः नकारः अस्ति तदुत्तरवर्ती यः इकारः तस्यापि इति संज्ञा भवति। मन् इति अवशिष्यते मनिन् इत्यस्य। नित्करणस्य भिन्नं प्रयोजनं भवति, इकारः तु उच्चारणसौकर्याय। क्वनिप् इत्यत्र पकारस्य हलन्त्यम् इत्यनेन इति संज्ञा भवति, ककारस्य लशक्वतद्धिते इत्यनेन इति संज्ञा भवति। इकारः अत्रापि उच्चारणार्थः अस्ति, वन् इति अवशिष्यते। क्वनिप् इत्यस्य किम् अवशिष्यते? वन् इति। एवमेव वनिप् एतस्यापि वन् अवशिष्यते, पकारस्य इति संज्ञा, इकारः उच्चारणार्थः। विच् इति तु सर्वलोपी प्रत्ययः भवति। चकारस्य इति संज्ञा हलन्त्यम् इत्यनेन, इकारः उच्चारणार्थः, वेरपृक्तस्य इत्यनेन सूत्रेण वकारस्यापि लोपः अत्र भवति इति। तर्हि एते प्रत्ययाः धातोः स्युः, नाम सामान्यतया अत्र उच्यते कस्माचिदपि धातोः एते भवितुम् अर्हन्ति इति। प्राक्तनसूत्रेषु तु धातवः कदाचित् परिगणिताः स्युः, उपपदानि अपि निश्चितानि स्युः। अत्र तथा नास्ति, अत्र भिन्नानि भिन्नानि उपपदानि भवितुम् अर्हन्ति, लक्ष्यानुसारिणः धातवश्च अत्र भवितुम् अर्हन्ति इति सूत्रस्य अस्य अर्थः भवति मान्यः। महोदय, अन्ये तत्र आम् आम् वदन्तु। छन्दसि इति निवृत्तम् इत्युक्ते किम् अस्ति? नाम किं, केन निवृत्तम्? तद् व्याख्यानेन निवृत्तं, नाम तस्य अत्र अनुवर्तनं निवृत्तं, तस्य अनुवृत्तिः अन्येभ्योऽपि दृश्यन्ते इत्यत्र न भवति इति। किं न भवति? एते प्रत्ययाः न भवन्ति वा? नाम अत्र पश्यन्तु, अष्टाध्याय्याम् अधुना दर्शितवान् खलु, आम् आम् दृष्टम्। विजुपे छन्दसि। पूर्वम् हा, अन्यानि सूत्राणि सन्ति किल? उपपदे यजच्छन्दि विच् प्रत्ययः भवति, एतेन उच्यते। सत्यम्। छन्दसि नाम वेदे एव भवति इति, वेदे भवति इति।
पुनः सत्यम्। वेदे मनिन् क्वनि वनिप् एते प्रत्ययाः अपि भवन्ति। छन्दसि इत्यस्य अनुवृत्तिः आतो मनिन् क्वनि वनिपश्च इत्यत्रापि भवति अस्तु। खलु। हम्म। परन्तु ओ, छन्दसि शब्दः निवृत्तम् इति वदति वा? अस्तु अस्तु। छन्दसि इति पदस्य अनुवर्तनं निवृत्तम्। ओ, एवं वा? अस्तु अस्तु, अवगतं, कुत्र क्षम्यतां महोदय। निवृत्तम्? अन्येभ्यो दृश्य अन्येभ्यो दृश्यन्ते, सत्यम्, इत्यत्र अस्तु। निवृत्तम्। इत्यत्र तस्य अनुवृत्तिः न भवति इति। एवं खलु। अतः एव एते प्रत्ययाः अवगतम् अवगतम्। विजुपे विच् उपे छन्दसि, विजुपे छन्दसि तत्र विच् प्रत्ययः उक्तः। आतो मनिन् क्वनि वनिपश्च इत्यत्र ये मनिनादयः प्रत्ययाः उक्ताः ते धातुभ्यः धातोः भवन्ति इति। नाम छन्दसि वेदः इति निवृत्तं, छन्दसि इति नाम वेदे भवन्ति इति विषयः यदि निवृत्तः तर्हि लोके अपि एते प्रत्ययाः सम्भवन्ति। एतदर्थमेव एतत् सूत्रं कृतम् अस्ति इति अस्ति विषयः मन्ये। अवगतं महोदय। एवं मन्ये। रूपं साधनीयमस्ति अस्माभिः। मनिं प्रत्ययान्तं रूपं साधनीयमादौ। सुशर्मा इति तत्र धातुं स्मारयति। श्रु श्रुहिंसायाम् इति धातुः भवति। अन्यत् सूत्रम् अस्ति किल, नेड् वशीकृति तद् इति वदति आगमिष्यति वा? आगमिष्यति क्रमेण अस्तु। तर्हि। यतः सुशर्मा इत्यस्य इति रूपस्य सिद्धिः यदा करणीया तदा मध्ये नेडवशित् इति सूत्रम् अपेक्षितं। कुत्र अपेक्षितं? तर्हि तत्रैव पठामः। आदौ तावत् पर्यन्तं गच्छामः यावत् पर्यन्तं नेडवशीकृति इत्यस्य सूत्रस्य अपेक्षा न भवेत्। तस्य अपेक्षा यदा भविष्यति तदा एव तत् सूत्रम् उपस्थापयिष्यामः। एषा एका शैली भवति। भवन्तः अवगमिष्यन्ति। पश्यन्तु कथम् अवधानेन किञ्चित् पश्यन्तु। नाम मया किमर्थम् एतत् सूत्रम् आदौ न पठितं? किमर्थं? ततः पूर्वम् अन्यविधविषयम् अवतरणिकारूपेण वदन्नस्मि, येन अस्य सूत्रस्य नेडवशीकृति इति सूत्रस्य आवश्यकता स्पष्टा भवेत्, स्पष्टतां गच्छेत् इति। आम्। तर्हि सु इति उपपदे श्रुहिंसायाम् इति धातोः मनिन् इति प्रत्ययः भवति। अन्येभ्योऽपि दृश्यन्ते इति सूत्रेण का स्थितिः जायते? सु श्रृ मन् अस्याम् अवस्थायां तत्र सार्वधातुकार्धधातुकयोः इत्यनेन सूत्रेण श्रृ इत्यत्र यः ऋ वर्णः तस्य स्थाने गुणः भवति। अ स च पुरन्रपरः इति शास्त्रेण रेफपरः सन् प्रवर्तते, रपरः सन् प्रवर्तते। अर् इति गुणः भवति। सु शर् मन्, सु शर् मन् इत्यस्यां स्थितौ तत्र मन् इति यः प्रत्ययः अथवा मनिन् इति यः प्रत्ययः अस्माकं सविधे अस्ति सः अस्ति आर्धधातुकसंज्ञकः मान्यः। केन तस्य आर्धधातुकसंज्ञा? आर्धधातुकं शेषः इत्यनेन तस्य आर्धधातुकसंज्ञा भवति। तिंशित् सार्वधातुकं तिङ् यः नास्ति षित् यः नास्ति तस्य आर्धधातुकसंज्ञा भवति इति पठ्यते अथवा उच्यते। ततः अत्र किं जायते? एषः मनिन् प्रत्ययः यस्य मन् अवशिष्टमस्ति वलादिः अपि अस्ति।
वलादिर्नाम वल् प्रत्याहारस्य वर्णः अस्य आरम्भे अस्ति। सः कः? सः मकारः। मन् इत्यत्र यः मु इति वर्णः सः वल् प्रत्याहारस्य वर्णः। अतः अत्र किं जायते? आर्धधातुकस्येड् वलादेः इत्यनेन सूत्रेण इडागमस्य प्राप्तिः भवति। यदि इडागमः जातः तर्हि तु सु शर् इ मन् सुशरिमन्, ततः विभक्तिकार्ये कृते सुशरिमा सुशरिमाणो सुशरिमाणः इत्यादीनि अनिष्टानि रूपाणि स्युः। अतः प्रकृते सुशर् मन् इति स्थिते आर्धधातुकस्येड्वलादेः इत्यनेन सूत्रेण प्राप्तस्य इडागमस्य निषेधः अपेक्षितः। तदर्थम् इदानीमग्रे सूत्रं पठनीयम् अस्ति, नेड्वशीकृति इति। एतावान् विषयः स्पष्टः वा मान्ये? आं महोदय, स्पष्टः अस्ति। अधुना तर्हि सूत्रं पठ्यते, नेड्वशीकृति इति। न अव्ययपदम्, इट् प्रथमा विभक्तेः एकवचनान्तं, वशी इति सप्तमी विभक्तेः एकवचनान्तं, कृति इत्यपि सप्तमी विभक्तेः एकवचनान्तं। सूत्रे सूत्रार्थः सन्निहितः अस्ति। तत्र वश् प्रत्याहारे ये ये वर्णाः भवन्ति तान् वयं जानीमः। हयवरट् इत्यस्य वकारादारभ्य जबगडदश इत्यस्य शकारेण इति संज्ञकेन वश् प्रत्याहारः साध्यते। तत्र वशि इति विशेषणं भवति, कृति इति विशेष्यं भवति। अतः विशेष्ये विशेषणे च लब्धे प्रकृते तदन्तविधिं प्रबाध्य यस्मिन् विधिस्तदादावल्ग्रहणे इत्यनेन तदादिविधिः भवति। अतः सूत्रार्थः एवं जायते, वशादेः नाम आदेः इति अर्थः तदादिविधिद्वारा लभ्यते। वशादेः कृतः इण् न स्यात्। नाम यदा कश्चन कृतप्रत्ययः तादृशः भवति, कस्माच्चित् धातोः परतः कश्चन तादृशः कृतप्रत्ययः भवति यस्य कृतप्रत्ययस्य प्रथमः वर्णः वश् प्रत्याहारस्थः भवति। तादृशस्य कृतप्रत्ययस्य वशादेः कृतप्रत्ययस्य आर्धधातुकस्य डबलादेः इत्यनेन प्राप्तः यः इडागमः सः न भवति, न स्यात्। मनिन् इत्यत्र यः मकारः अस्ति सः वश् प्रत्याहारे अन्तर्भवति मान्यः। अतः प्राप्तस्य इडागमस्य अत्र निषेधः जायते। तस्मात् इडागमः निवृत्तः, तुषर्मन् इति जायते। तुषर्मन् ततः सुप्रत्ययः, ततः सर्वनामस्थाने चासम्बुद्धौ इत्यनेन उपधः दीर्घः। सुशर्मान् स हल्ङ्याभ्यो दीर्घात् सुतिस्य पृक्तं हल् इत्यनेन सूत्रेण सलोपः। सूयेतसे यः स अवशिष्यते तस्य लोपः। तुषर्मन् न लोपः प्रातिपदिकान्तस्य इत्यनेन तत्र नकारस्य अपि लोपः। सुशर्मा इति रूपं सिद्धं भवति। सुशर्मा सुशर्माणो सुशर्माणः किमपि एवमेव शर्मा शब्दः अपि सिद्धः भवति। केवलात् पृ धातोः मनिन् प्रत्ययः कृतश्चेत् शर्मा
इति रूपमपि सिद्धं भवति। श्रीणाति अर्थात् हिंसां यः करोति, परन्तु कस्य हिंसां करोति तर्हि तत्र निर्वचनमुच्यते कोशादिषु। श्रीणात्यशुभम् इति शर्मा, अर्थात् अशुभस्य अमङ्गलस्य हिंसां करोति यः, सः शर्मा भवति इति। सु उपसर्गः साधितश्चेत् तर्हि सुशर्मा इति रूपं सिद्ध्यति इति अस्ति। वर्मा वृ धातोः वर्मा इत्यपि रूपं साधितुं शक्नुमः। सुवर्मा, सुधर्मा, धृ धातोः मनिन् प्रत्ययकृते सुधर्मा इत्यपि अत्र अन्यानि रूपाणि अपि अवगन्तुं शक्यन्ते नान्यः। किमेष विषयः स्पष्टः वा? आं महोदय, स्पष्टमस्ति। हा। अग्रिमम् तर्हि उदा केवलं शर्मा शब्दः तु कथं भवति सामान्यरीत्या? हा, तत्र साक्षात् श्रु धातुः यः अस्ति, हम्म। तस्मात् प्रत्ययः कर्तव्यः। तदर्थम् उणादिप्रत्ययः भवति वस्तुतः सर्वधातुभ्यो मनिन्। ओ यथा अत्र एवम्, तु अस्तु। उपपदमपेक्षितमस्ति। आम्, अत्र तु उपपदमपेक्षितमस्ति, अतः सत्यं अनुपपदे शर्मा इति सति भवति। तत्र उणादयः अपि कृतप्रत्ययाः एव खलु। अतः उणादिषु एकं सत्यं। सूत्रं पठ्यते सर्वधातुभ्यो मनिन्, तेन मनिन् प्रत्ययः कर्तव्यः। अन्या प्रक्रिया यथा अत्र चर्चिता, नाम इडागमस्य प्राप्तिः पुनः नेडवशीकृत इत्यनेन निषेधाः, तत्सर्वं यथा अत्र तद्वदेव। हम्म। अस्तु अस्तु अस्तु, अवगतम्। एवम्। अवगतं महोदय। अस्तु महोदय। अग्रिमम् उदाहरणं भवति प्रातरित्वा इति। अत्र पश्यन्तु, इण् धातोः क्वनिप् नाम तत्र प्रातः इण् धातुः कस्मिन् अर्थे? गत्यर्थे। तर्हि तत्र प्रातः गतिं करोति यः, सः प्रातरित्वा भवति। प्रातः एति इति प्रातरित्वा। तर्हि अत्र प्रातर् इति अव्यये उपपदे इण् गतौ इति धातोः वनिप् प्रत्ययः भवति मन्ये। वनिपः उदाहरणमिदं वर्तते, तदेव उक्तं खलु। न न, क्वनिप् क्वनिप् एव। अस्तु अस्तु। मनिनः उदाहरणं दृष्टं। शर्मा क्वनिप् क्वनिप्, आम् क्वन् क्वनिप् इति। भवति। क्वनिपः अपि वन् अवशिष्यते। का स्थितिः जाता? प्रातर् इण् एतस्य इ अवशिष्यते, प्रातर् इ वन्। ककारस्य लशक्वतद्धित इत्यनेन निरसनेन पकारस्य हलन्त्यमित्यनेन इकारः उच्चारणार्थः। तर्हि क्वनिपः कित्करणसामर्थ्यात् सार्वधातुकार्धधातुकयोः इत्यनेन धातुः यः अस्ति इ, तस्य गुणः न भवति, अन्यथा प्रातर् ए इति भवति स्म। ङीति च इत्यनेन गुणः, प्राप्यमाणः गुणः तत्र निषिद्धः जायते, तस्य निषेधः जायते। अतः प्रातर् इ वन्। एष पित् अपि अस्ति, पित्करणे अपि प्रयोजनम् अस्ति। किं? ह्रस्वस्य पितिकृति तुक् इत्यनेन सूत्रेण तुगागमः। अतः तुकः अत्र त अवशिष्यते। ककारस्य इति संज्ञा भवति, उकारः उच्चारणार्थः, केवलं त इत्येव अवशिष्यते। अतः प्रातर् इ त वन्, प्रातरित्वन्। पश्चात् यथा राजन् शब्दस्य प्रक्रिया तदेव। उपधा दीर्घः सुलोपः नलोपः, प्रातरित्वा प्रातरित्वानौ प्रातरित्वानः इत्यादीनि रूपाणि सिद्धानि भवन्ति। साक्षात् कस्य कृते एषः शब्दः अस्ति? एकवारं कोशं पश्यामः। अमरकोशः। प्रातरित्वन्, प्रातरित्वा
दर्शयति वा किमपि? प्रातरित्वा न दर्शयति। हा, अस्ति अस्ति। प्रातः इति तु अस्ति। प्रातःकाल अस्तु। प्रातरित्वम् इति न दृश्यते। अस्तु, तर्हि सद्यः नाम व्युत्पत्तिगतः यः अर्थः लब्धः सः एव द्रष्टव्यः। नाम यः प्रातः एति गच्छति, यः कोऽपि सः प्रातरित्वा भवति। विशेषेण कस्यचित् देवस्य नाम विशेषः अस्ति, एतदर्थं द्रष्टव्यम्, इतोपि अनुसन्धानं तत्र कर्तव्यम्। उदाहरणं तु एवम् अत्र अवगन्तव्यम्। एवञ्च मनिनः क्वनिपः च उदाहरणम् अस्माभिः दृष्टम्। किं वदन्ति मान्यः? अग्रिमानि वनिपः विचः अपि उदाहरणं पश्यामः अथवा अग्रिमकक्षायाम्? महोदय, प्रातरित्वा इत्युक्ते किम् अस्ति? तद् प्रातः काले यः गमनं करोति इणगतौ। ओ, कर्तृर्थे प्रातरित्वा। खलु एते हम्म। प्रत्ययाः। तर्हि वाक्यं कथं भवति? प्रातरित्वा सः हा, अहम् गच्छति इति भवति वा? अहं तु श्वः प्रयाणं करिष्यामि, अतः अहं तु श्वः हम्म। प्रातरित्वा भविष्यामि। अथवा ओ, अहम् एवं। अहं प्रातरित्वा प्रातःकाले अस्मि। गच्छामि। अहं प्रातरित्वा अस्मि। स्त्रीलिङ्गे भवति तत्र विशेषण प्रातरित्वरी। हा? इत्वरि इति भवति वा? वनो रच। प्रातरित्वा इति। वनो वनो रच। तत्र ङीप् अपि भवति, नकारस्य रेफा अपि भवति इति स्त्री प्रत्ययप्रकरणे पठिष्यामि। ओ, तर्हि स्त्रीलिङ्गे किं भवति महोदय? प्रातरित्वरी। प्रातरित्वरि इत्वरि इति भवति। प्रातरित्वरी अस्तु। इति भवति। हम्म, एवम्। अस्तु। तथास्ति। अस्तु। हम्म, प्रातत्वन् इति शब्दः अस्ति न तत्र प्रातरित्वन् शब्दः। हा, तस्य अस्तु। प्रातरि इति प्रातरित्वन् इति उपपदे। प्रातिपदिकमस्ति। आ, प्रातरि इति उपपदे इणगतौ इति धातोः आ, हम्म। क्वनि प्रत्ययं कृत्वा सिद्ध्यति सः शब्दः। अस्तु अस्तु। एव- अवगतं महोदय। एवं मन्यः। अग्रिमकक्षां कुर्मः महोदय। अस्तु मान्यः, अस्तु। तर्हि अद्य एतावदेव भवतु। मङ्गलाचरणं कुर्मः। सूत्र सूत्रद्वयं कृतं किल? सूत्रत्रयं कृतम् अद्य आम् तु। आम्, अस्तु, अन्येभ्यो तर्हि दृश्यन्ते हम्म। नेड्वशि कृति। दुः दुहः कप् कब्घश्च कप् अन्येभ्यो कप् दृश्यन्ते कुहः नेड्वशि कपश्च। इति मन्यः। अस्तु। अस्तु तर्हि। ॐ विश्वानि देव सवितर्दुरितानि परासुव यद्भद्रं तन्न आसुव। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। श्रौत्रार्हन्ति जनैर्गुणैर्महर्षिभिर्हृदिवन्तोष्टुयमानोऽप्यगुणो विभुर्विजयते तरान्। पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः पाणिनिकात्यायनपतञ्जलिभ्यः शब्दविद्यासम्प्रदायकृतृभ्यो नमऋषिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। एवञ्च वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य पूर्वकृदन्तप्रकरणस्य अस्य एकषष्टितमः पाठः अस्माकं क्रमे सम्पन्नताङ्गतः। अग्रिमे पाठे अग्रिमं विषयमादाय पुनः उपस्थिताः भविष्यामः। तावता नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः मान्यः प्रणामः।